चण्डिका वै। ओमस्य श्रीदेवी कवचस्य संहारीषिः अनुष्टुप् छन्द चामुण्डदेवता श्रीदेवी प्रीत्यर्थं सप्तशोती पठं करोति विनियोगः। ॐ मार्कण्डेय उवाच। ॐ परमं लोके सर्वरक्ष्याकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। स्वस्ति गुह्यतमं विप्र सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तत्शृणुस्व महामुने। प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनी तथा सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तितः। उक्त्यानेतानि नामानि ब्रह्मणैव महात्मना अग्निनादज्जमानास्तु शत्रुमध्यगतारणे विषमे दुर्गमे चैव भयातः शरणं गतः। न तेषां जायते किञ्चित् अशुभं सङ्कटे आपदं न तपस्सन्ति शोकदुःखभयङ्करीं यैस्तु भक्त्या स्मृता नित्यं ते समृद्धि प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसि दण्ड संशयः वेदसंस्थातु चामुण्डा वराही महिषासुना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना नारसिंही महावीर्या शिवदूती महाबला महेश्वरी विषारूढा कौमारी वाहना लक्ष्मीः पद्मसना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्रह्मी हंससमारूढा सर्वाभरणभूषिता विद्वेता मातरः सर्वः सर्वयोगसमन्वितः नानाभरणसौभड्या नानारत्नोपशोभितः श्रेष्ठैश्च मुक्तिकैः सर्वा दिव्यहाराफलम्बिभिः इन्द्रनीलैर्महानीलैः पद्मरागैः सुशोभनैः दृश्यन्ते रथमारूढा दिव्यक्रोधसमाकुलाः शङ्खं चक्रं गदां शोक्तिं फलं च सुरायुधं खेटकं कमलं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तनाम भयाय च धारयन्ता उधारीथ्यं देवनां च हिताय वै। नमस्तेऽस्तु महारुद्रे महाघोरपराक्रमे महाबले महोदसाहे महाभय विनाशिनि त्राहि मां दिवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनीं प्राच्यां रक्षतु मामिन्द्री आग्नेय्यामग्निदेवता दक्षिणेऽवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पादुकौबेरी वैशान्यां शूलधारिणी ऊर्ध्वं ब्रह्मणि मे रक्षेत् अधस्ताद् वैष्णवी तथा एवं दशो दिशो रक्षेत् चामुण्डा समवाहना। जया मामग्रतः पातु विजया पातु पृष्ठतः अजिता मम पार्श्वे तु दक्षिणे च पराजिता शिखां मे द्वतिनी रक्षेत् उमामूर्ध्निरवस्थिता मालाधूरिललाटे च भ्रुवौ रक्षे जशोषिणी नेत्रयो चित्रनेत्रा च यमघण्टा पार्श्वे त्रिनेत्रा च त्रिशूलेन भ्रुवोर्मध्ये च चूर्णिका शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपालं कालिका रक्षेत् कर्णमूले तु शङ्कुरी नासिकायां सुगन्धा च उत्तरुष्ठे च चतुर्थिका अधरे चामृतावाला जिह्वां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च। मुखे कामाक्षि जीवकां रक्षेत् वाचं मे सतमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धूरि नीलग्रीवा कण्ठे नौलिकां नलकूबरी स्कन्धयो खड्गिनी रक्षेत् बाहुनी वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका जङ्गुलीषु च नखान् सुरेश्वरी रक्षेत् कुक्षौ रक्षे नरेश्वरी स्तनौ रक्षेत् महादेवी मनसोकविनाशिनी हृदये ललिता देवी उदरे सुरधारिणी नाभूतकामिनी रक्षेत् गुज्जं गुज्ज्वेश्वरी तथा मित्रं रक्षतु दुर्गन्धा पायु मे गुज्जवाहिनी कट्यां भगवती रक्षेत् ऊरु मे मेघवाहन जङ्घे महाबला रक्षेत् जानु माधवनायिका गुल्फयोर्नरसिंही च पादपृष्ठे तु कौशिकी पदाङ्गुली श्रीधुरी च तलं पातालवासिनीं नखान्तष्टकराली च निशांश्चैवोर्धकेशिनी रोमकूपेषु कौमारी त्वचं योगेश्वरी तथा रक्तमज्जावसावंसानि अस्ति मेदांसि पार्वतीम् अन्त्राणि गदरात्री च पित्वं च मुकुटेश्वरीम् पद्मावती पद्मकोशे कपिचूडा ज्वालामुखी नखज्जालम् अविद्या सर्वसन्धिषु शुक्रां ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षन् मे धर्मधारिणी प्राणापानो तथा वैनम् उदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणान् कल्याण शोभन रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेत् नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु पार्वती यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणी मे रक्षेत् गोसून् रक्षेत् चूर्णिका पुत्रान् रक्षेत् महालक्ष्मीर् भार्यान् रक्षतु भैरवीं धनेश्वरी धनं रक्षेत् कौमारी कन्यकां तथा पन्थानं पदा रक्षेत् मार्गं तथा राजद्वारे महालक्ष्मी विजया धर्मतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पपनाशिनी सर्वरक्षाकरं पुण्यं कवचं सर्वदा जपेत् इदं रहस्यं विप्रर्षि भक्त्या तवो मयोदितं पादमेकं न गच्छेत्तु युधिष्ठिरमदमनहं कवचेकमितो नित्यं यत्र यत्रैव गच्छति तत्र तत्रालाभश्च विजय सर्वकालिकः यं यं चिन्तयति कामं त्वं तं प्राप्नोति निश्चितं परमिष्टमातुलं प्राप्स्यते भूतले पुमान् निर्भयो जाते मर्त्य संग्रहे स पराजितः त्रैलोक्ये त्वभेद पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानां विदुर्लभं य पठेत् मयतो नित्यं त्रिसन्धं श्रद्धानीतः दैवी कला भवेत् तस्य त्रैलोक्ये अपराजितः जीवेत् वर्षशतं साग्रम् अपमृत्यु विभूर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चैव यद्वीशम् अभिचारणे सदवाणि मन्त्रयन्त्राणि भूतले भूतरः पितराश्चैव कुलजामाला डाकिनी शाकिनी तथा अन्तरिक्ष चरा घोरा डाकिन्यश्च महारवा भूतपिशाचाश्च रक्षगन्धर्वरक्षसः ब्रह्मरक्षसवेतालः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचेनावृतो हि यः मानोन्नतिर्भवेद्राज्ञो तेजो वृद्धि परा भवेत् यशो वृद्धिर्भवेत् पुंसां कीर्ति वृद्धिस्तु जायते तस्मात् जपे सदा भक्त्या कवचं कामदां जपे। सप्तशतीं चूर्णीं कृत्वा धूपभजं पुरा निर्विघ्नेन भवेत् सिद्धि चूर्णी जप समुद्भवा यावद् भूमण्डलं धाद्ये सस्वैरवनकाननं तावत् तिष्ठति मे दिन्यं सन्तति पुत्र पौत्रीकीं देहान्ते परमं स्थानं सुरैरूपी सुदुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः तत्र गच्छति सत्त्वासु पुनश्चागमनं नहि लभते परमं स्थानं शिवेन समतां व्रजेत्। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्।